पांडवः नैयसन्न्यस्त संकल्पो योगी भवति कश्चन आरुरुक्षोर्मुनिर्योगम् कर्मकारणमुच्यते योगारूढस्य तस्यैव कारणमुच्यते यदा हिनेन्द्रियार्थेषु कर्मस्वनुषज्यते सर्वसंकल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानम् आत्मानमवसादये आत्मैव ह्यात्मनो बन्धु आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रिय युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सुहृन्मित्रार्युदासीन मध्यस्थद्वेष्यबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सतत आत्मानं रसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रह शुचोदेशे प्रतिष्ठाप्य स्थिरमासनमात्मनः शैलाजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जात् योगमात्मविशुद्धये समं काय शिरोग्रीवं धारयन्नचलं स्थिरः संप्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिर् ब्रह्मचारी व्रते स्थितः मनस्संयम्यमच्चित्तो युक्त आसीत मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं
निर्वाण परमा शान्तिं निर्वाण परमा मत्संस्थामधिगच्छति मत्संसामधिगच्छति नात्यश्नतस्तु योगोऽस्ति नात्यश्नतस्तु योगोऽस्ति चैकान्तमनश्नत चैकान्तमनश्नतः न चाति स्वप्नशीलस्य न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन जाग्रतो नैव चार्जुन विहारस्य युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य युक्तस्वप्नावबोधस्य योगो भवति दुःखः योगो भवति दुःखः यदा विनियतं चित्त यदा विनियतं चित्त आत्मन्येवावतिष्ठते आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो निःस्पृहः सर्वकामेभ्यो युक्तयुच्यते तदा युक्तयुक्तुच्यते तदा यथा दीपो निवातस्थो यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य योगिनो यतचित्तस्य यतो योगमात्मनः यतो योगमात्मनः यत्र परमते चित्तं यत्रो परमते चित्तं निरुद्धं योगसेवया युद्धं योगसेवया यत्र चैवात्मनात्मानं यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तत् सुखमात्यन्तिकं यद्य विग्राह्यमतीन्द्रियम् वेत्ति यत्र न चैवायं यत्र न चैवायं सिद्धश्चलति तत्त्वतः चलति तत्त्वतः यं लब्ध्वा चापरं लाभं यं लब्ध्वा च परं लाभं मन्यतेनाधिकं ततः मन्यतेनाधिकं ततः यस्मिन् स्थितो न दुःखेन यस्मिन् स्थितो न दुःखेन नापि विचाल्यते गुरुणापि विचाल्यते तं विद्यात् दुःखसंयोगं तं विद्या दुःखसंयोग योगं योगसंज्ञितं योगं योगसंज्ञितं स निश्चयेन योक्तव्यो प्रनिश्चयेन यतव्यो योगो निर्विण्णचेतसा योगो निर्विण्णचेतसा सङ्कल्पप्रभवान् कामान् सङ्कल्पप्रभवान् कामान् त्वा सर्वान् शेषतः त्यक्त्वा सर्वान् शीशतः मनसेन्द्रियग्रामं मनसेन्द्रियग्रामं विनियम्य समन्ततः विनियम्य समन्ततः शनैः शनैरुपरमे शनैः शनैरुपरमे विद्याधृतिगृहीतया विद्याधृतिगहीतया आत्मसंस्थं मनः कृत्वा आत्मसंस्थं मनः कृत्वा न किञ्चिदपि न चिन्तये किञ्चिदपि चिन्तये यतो यतो निश्चरति यतो यतो निश्चरति मनश्चञ्चलमस्थिरम् मनश्चञ्चलमस्थिरम् ततस्ततो नियम्येत ततस्ततो नियमेत आत्मनेव वशं नयेत् आत्मनेव वशं नयेत् प्रशान्तमनसं ह्येन प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् योगिनं सुखमुत्तमम् उपेति शान्तरजसम् उपैति शान्तरजसम् ब्रह्मभूतमकल्मषम् ब्रह्मभूतमकल्मषम् युञ्जन्नेवं सदात्मानं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः योगी विगतकल्मषः येन ब्रह्मसंस्पर्शः सुखेन ब्रह्मसंस्पर्श अत्यन्तं सुखमश्नुते अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतसमात्मानं सर्वभूतानि चात्मनि सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि तस्याहं न प्रणश्यामि स मे न प्रणश्यति स च मे न प्रणश्यति सर्वभूतस्थितं यो मां सर्वभूतस्थितं यो मां भजते कत्वमास्थितः भजते कत्वमाश्रितः सर्वथा वर्तमानोऽपि सर्वथा वर्तमानोऽपि स योगी मयि वर्तते योगी मयि वर्तते आत्मोपम्येन सर्वत्र आत्मोपम्येन सर्वत्र अहं च मयि पश्यति अर्जुन
सर्वं पश्यति अर्जुन सुखं वा यदि वा दुःखं सुखं वा यदि वा दुःखं स योगी परमो मतः स योगी परमो मतः अर्जुन उवाच अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन साम्येन मधुसूदन एतस्याहं न पश्यामि एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिरा चञ्चलत्वा स्थितिं स्थिरा चञ्चलं हि मनः कृष्ण चञ्चलं हि मनः कृष्ण बलवदृढम् प्रमाथि बलवदृढम् तस्याहं निग्रहं मन्ये तस्यां निग्रहं मन्ये वायोरिव सुदुष्करम् वायोरिव सुदुष्करम् श्रीभगवानुवाच श्रीभगवानुवाच असंशयं महाबाहो असंशयं महाबाहो दुर्निग्रहं चलम् मनोदुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय अभ्यासेन कौन्तेय वैराग्येन च गृह्यते वैराग्येन च गृह्यते असंयतात्मना योगो असंयतात्मना योगो दुष्प्रापैति मे मति दुष्प्रापैति मे मति वश्यात्मना तु यतता वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः शक्यवाप्तुमुपायतः अर्जुन उवाच अर्जुन उवाच अयति श्रद्धयोपेतो ऐति श्रद्धयोपेतो योगाच्चलितमानस योगाचलितमानस अप्राप्य योग संसिद्धिम् अप्राप्य योग संसिद्धि कां गतिं कृष्ण गच्छति गतिं कृष्ण गच्छति कच्चिन्नो भयविभ्रष्टः कच्चिन्नो भयविभ्रष्ट छिन्नाभ्रमिव नश्यति छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो अप्रतिष्ठो महाबाहो मूढो ब्रह्मणः पथि विमूढो ब्राह्मणपथि एतन्मे संशयं कृष्ण तन्मे संशयं कृष्ण चेतुमर्हस्य शेषतः हेतुमर्हस्य शेषतः तदन्यः संशयस्यास्य तदन्यसंशयस्यास्य चित्तानयुपपद्यते चित्तानयुपपद्यते श्रीभगवानुवाच श्रीभगवानुवाच पार्थनैवेह नामुत्र पार्थनैवेहामुत्र विनाशस्तस्य विद्यते विनाशस्य विद्यते नहि कल्याणकृत् कश्चित् नहि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् प्राप्य पुण्यकृतां लोकान् छित्त्वा शाश्वती समाः शुद्ध्वा शाश्वती समः शुचीनां श्रीमतां गेहे शुचीनां श्रीमतां गेहे योगभ्रष्टो विजायते योगभ्रष्टो विजायते अथवा योगिनामेव अथवा योगिनामेव हे भवति धीमता कुले भवति धीमता एतद्विदुर्लभतरम् एतद्दुर्लभतरम् लोके जन्म यदीदृशम् लोके जन्मयदीदृशम् तत्र तं बुद्धिसंयोगम् तत्र तं बुद्धिसंयोगम् लभते पौर्वदेहिकम् लभते पौर्वदेकम् यतते च ततो भूयस्य यतते च ततो भूय संसिद्धो कुरु नन्दन संसिद्धो कुरुनन्दन पूर्वाभ्यासेन तेनैव पूर्वाभ्यासेन तेनैव क्रियते वशोऽपि सः क्रियते वशोऽपि सः जिज्ञासुरपि योगस्य जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः योगी संसिद्ध किल्बिषः अनेक जन्म संसिद्ध अनेक जन्म संसिद्ध तो याति परां गतिम् ततो यान्ति परां गतिम् तपस्विभ्योऽधिको योगी तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी कर्मिभिश्चाधिको योगी तस्माद्योगी भवार्जुन तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां
योगिनामपि सर्वेषां मद्गतेनान्तरात्मना भजतेनान्तरात्मना श्रद्धावान् भजते यो माम् श्रद्धावान् भजते यो मां समे युक्ततमो मतः समे युक्ततमो मतः समे युक्ततमो मतः समे युक्ततमो मतः ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो आत्मसंयमयोगो नाम षष्ठोऽध्यायः नाम षष्ठोऽध्यायः